भन्दवाङ्गिनः जुम्नेर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रथितिश्च मे भीतिश्च मे ततुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे च्युतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे ज्ञानश्च मे दुश्च मे चित्तं च मा तंज मे वाक्ष मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे नक्षश्च मे बलं च भवोदश्च मे सहस्त्र महायुश्च मे जनाच म आत्मा च मे धनोश्च मे सर्व च मे वर्म च मे गानि च मे स्थानि च मे परोगं च मे शरीराणि च मे ज्येष्ठं च महाधिपत्यं च मे मन्युश्च मे भावश्च मे मश्च मे अम्भश्च मे देवा च मे महिमा च मे वहिमा च मे प्रतिमा च मे श्री भूरिनाथ समेत पद्मावती समेत लक्ष्मी वेंकटेश्वर स्वामिनः जीर्णोद्धार प्रतिष्ठापना महोत्सवांग नूतन विमान गोपुर प्रतिष्ठापना महोत्सवांग तृतीय दिवसस्य प्रातः काले वासुदेव कुंडे वृद्धकुंडे प्राणादि दाशवाजिन्यास होमे कर्मणि प्राण प्रतिष्ठापना होम कर्मणि एतत् कर्म परसमाप्त्यर्थं पुरुषसूक्तेन शांति तिरुहोमाञ्च होष्यामि। ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् तभोमिं विश्वतो भृत्वा अत्यतिष्ठत्तजाङ्गलग्रस्वाहा यद्धोदं यद्गव्योः अदामृतद्वस्येदानः यदनरेणाभिरोहति स्वाहा एतावानस्य महिमा अध्यायागस्य पौरुषः पादस्य विश्वभूतानि विपादस्यापदन्ति विस्वाहा विपादोद्भवदे पुरुषः पादस्येह भवात् पुनः ततो विश्वं यज्ञावते शासनानसने अभिस्वाहा तस्मात् विनारजायत विराजोऽधिपुरुषः प्रजातोऽध्यरिष्यणा पश्चात् स्वाहा यत्पुरुषेण हविषा देवायज्ञवदं वदा वसन्तास्यासीराज्यम् ग्रीष्मयुद्धशरद्विस्वाहा सप्तास्यासन् बलितयः सप्तसमितः कृताः देवायज्ञं दन्वानाः अभक्तं पुरुषं वसं स्वाहा तैयज्ञं बलिः च प्रोक्षन् पुरुषं जातमग्रतः